राधसः सहमादयत्यै उभादातारा विशाखो रयीणामुभावाजस्य सातये हुवेवा अश्रवगो हि भूरिदावत्तरावां विजामातुरुतवाघास्यालात् अथा सोमस्य प्रयते युवभ्यामिन्द्राग्निस्तोमं जनयामि नव्यम् इन्द्राग्निनवतिं पुरोधासपत्नीरधूनुतम् साकमेकेन कर्मणा शुचिन्नस्तोमन्नवजातमद्येन्द्राग्निवृत्रहणायुषेधाम् उभाहिवागो सुहवाजो हवीमितावाजगो सद्यौषधेष्ठा वयमुत्वा वधस्पतेरथन्नवाजसादये धिदेवोषन्न युज्महे पधस्पधः परिपदिं वचस्यागामेन कृतोऽभ्यानर्कम् सनादासच्छुरुधश्चन्द्राग्राधियन्धेयगोऽशेषधाति प्रपूषा क्षेत्रस्य पदिना भयगो हि तेनेव जयामसि गामश्वम् पोषयित्वा समामृणादीदृशे क्षेत्रस्य पदे मधुमन्दमोर्विन्धेनुरिवपयो अस्मासु धुक्ष्वा मधुश्च्युतम् घृतमिव सुपूतमृतस्य नः पतयो मृणयन्तु अग्नेन यशुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जोराणमेनो भूयिष्ठान् देवमुक्तिम् विधेम आदेवानामपि पन्थामगन्मयच्छक्नवामतरनुः प्रवोढम् अग्निर्विद्वान् स यजात्सेदोतासो अध्वरान् सतून् कल्पयाति यद्वायुष्ठम् तदग्नये बृहदच्च विभावसो महिषीवत्वत्रयस्त्वद्वाजारुदीरते अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिनति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय शय्यो ममग्ने व्रतपासि देवामर्त्येष्वा वैयज्ञेष्वेड्यः यद्वो वयम् प्रमिनाम व्रतानि विदुषाम् देवा विदुष्टरासः अग्निष्टद्विश्वमावृणाति विद्वान् ये देवागो ऋतुभिः कल्पयाति आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवा यतः क्षरन्ति सिन्धवः तान् त्वा सर्वासा गोरुचा अभिषिञ्चामि वर्चसा समुद्र इवासि गह्मना सोमैवास्यदाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभुः अपायो द्रवणेरसः तपस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मौरसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्ये प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वा
पुरोयमयम् पुनः पुरोयमयम् पुरो भुवो भुवः पुरोयमयम् पुरो भुवः पुरो भुवो भुवः पुरः पुरो भुवस्तस्य दस्य भुवः पुरः पुरो भुवस्तस्य भुवस्तस्य दस्य भुवो भुवस्तस्य प्राणः प्राणस्तस्य भुवो भुवस्तस्य प्राणः तस्य प्राणः प्राणस्तस्य दस्य प्राणो भौवायनो भौवायनः प्राणस्तस्य दस्य प्राणो भौवायनः प्राणो भौवायनो भौवायनः प्राणः प्राणो भौवायनो वसन्तो वसन्तो भौवायनः प्राणः प्राणो भौवायनो वसन्तः प्राण इति प्राणः भौवायनो वसन्तो वसन्तो भौवायनो भौवायनो वसन्तः प्राणायनः प्राणायनो वसन्तो भौवायनो भौवायनो वसन्तः प्राणायनः वसन्तः प्राणायनः प्राणायनो वसन्तो वसन्तः प्राणायनो गायत्री गायत्री प्राणायनो वसन्तो वसन्तः प्राणायनो गायत्री प्राणायनो गायत्री गायत्री प्राणायनः प्राणायनो गायत्री वासन्ती वासन्ती गायत्री प्राणायनः प्राणायनो गायत्री वासन्ती गायत्री वासन्ती वासन्ती गायत्री गायत्री वासन्ती गायत्र्यै गायत्र्यै वासन्ती गायत्री गायत्री वासन्ती गायत्र्यै वासन्ती गायत्र्यै गायत्र्यै वासन्ती वासन्ती गायत्र्यै गायत्रं गायत्रं गायत्र्यै वासन्ती वासन्ती गायत्र्यै गायत्रम् गायत्र्यै गायत्रं गायत्रं गायत्र्यै गायत्र्यै गायत्रं गायत्रा गायत्रा गायत्रं गायत्र्यै गायत्र्यै गायत्रं गायत्रा गायत्रं गायत्रा गायत्रा गायत्रं गायत्रं गायत्रादुभागो सुरभागो सुर्गायत्रा गायत्रं गायत्रं गायत्रादुभागो सु गायत्रादुभागो सुरभागो सुर्गायत्रा गायत्रादुभागो सुरभागो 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 सुर्गायत्रा गायत्रादुभागो सुरभागो सु उभागो सुरभागो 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 सुस्त्रिवृद उभागो सुरित्युपा अगो उभागो सुस्त्रिवृत्रिवृद भागो सुरभागो सुस्त्रिवृत्रिवृतस्त्रिवृतस्त्रिवृत भागो सुरभागो सुस्त्रिवृत्रिवृतः उभागो सुरित्युपा अगो त्रिवृत्रिवृतस्त्रिवृतस्त्रिवृत्रिवृत्रिवृतोरधन्दरं त्रिवृतस्त्रिवृत्रिवृत्रिवृतोरधन्दरं त्रिवृत्रिवृतोरधन्दरगोरधन्दरं त्रिवृतस्त्रिवृतोरधन्दरगोरधन्दराग्रधन्दराग्रधन्दरं त्रिवृतस्त्रिवृतोरधन्दरगोरधन्दरं त्रिवृत इति त्रिवृतः रधन्दरगोरधन्दराग्रधन्दराग्रधन्दरगोरधन्दरगोरधन्दरात् वसिष्ठो वसिष्ठोरधन्दराग्रधन्दरगोरधन्दरगोरधन्दरात् वसिष्ठः रथन्दरमिति रथं परम् रथन्दरात् वसिष्ठो वसिष्ठो रथन्दराग्रधन्दरात् वसिष्ठर्षिर्वसिष्ठो रथन्दराग्रधन्दरात् वसिष्ठर्षिः रथन्दरादिति रथं परात् वसिष्ठर्षिर्वसिष्ठो वसिष्ठर्षिः प्रजापतिगृहीतया प्रजापतिगृहीतर्षिर्वसिष्ठो वसिष्ठर्षिः प्रजापतिगृहीतया ऋषिः प्रजापतिगृहीतया प्रजापतिगृहीतयर्षिर्षिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतयर्षिर्षिः प्रजापतिगृहीतया त्वया प्रजापतिगृहीतया त्वया त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्राणं प्राणं त्वया प्रजापतिगृहीतया प्रजापतिगृहीतया त्वया प्राणं प्रजापतिगृहीतयेति प्रजापतिगृहीतया त्वया प्राणं प्राणं त्वया त्वया प्राणं गृह्णामि गृह्णामि प्राणं त्वया त्वया प्राणं गृह्णामि प्राणं गृह्णामि गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्यः प्रजाभ्यो गृह्णामि प्राणं प्राणं गृह्णामि प्रजाभ्यः प्राणमिति प्राणं
गृह्णामि प्रजाभ्यः प्रजाभ्यो गृह्णामि प्रजाभ्यो यमयम् प्रजाभ्यो गृह्णामि प्रजाभ्योऽयम् नमो अस्तु सर्पेभ्यो ये केजर्हीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वासूर्यस्य रश्मिषु येषामप्सुरः कृतन्तेभ्यः सर्पेभ्यो नमः या इषवो यातु धानानां ये वनस्पति गौरणो